वदामसीति वदामसि तत्सर्वं विद्यते अयक्ष्मगुं सुमनाः सुमना इति सुमनाः अभ्यवोचते अधिवक्ता प्रथमः प्रथमो देव्यः भिषगिति भिषगे सर्वाणे जम्भयन् सर्वाः धान्यः असौ यः ताम्रो अरुणः भ्रुः सुमङ्गल इति सुमङ्गलः क्षेमाम् रुद्राभितः दिक्षुश्रिताः सहस्रशोभः अवैषा हेडगीमहे असौ यः अवसर्पति नीलग्रीवः नीलग्रीवो विलोहितः विलोहित इति विलोहितः एनं गोपाः गोपा इति गोपाः अदृशन्नुषहार्यः उदैनं विश्वभूतानि दृष्टः प्रयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय सहस्राक्षाय मेढुषे मेढुष इति मेढुषे अथो इत्यथो अस्य सत्त्वानः अहं देव्यः अकरन्नमः प्रमुञ्च धर्महस्मम् उभयोरार्तियोः जामिरिज्या हस्तैषवः अपराधाः भगवो पप अपेति पप अपदत्येत्यवदत्य त्वं सहस्राक्ष सहस्राक्षेति सहस्राक्ष शीर्यशल्याना शल्याना मुखाः शिवोनः सुमनाभव भवेति भव वीर्यमिति वीर्यम् अपद्दिनो विशल्यः विशल्य इति विशल्यः बाणवानिति बाणवाने अनेनस्य विषवमाभुः अस्य सङ्गतिः यादे चेतनुष्टमा एषमेति मेघोतम महोमते नवरिधनो अस्मान् विश्वतः त्वमयक्ष्मया बलिभुजा नमस्ते अश्वायुधाय।